वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः हार्दं स्वागतं समर्पयामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरणे विभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरस्य स्त्रीप्रत्ययप्रकरणम् अवीभावप्रकरणञ्च समाश्रित्य एतत् दशमं पत्रं प्रवर्तते। तत्र अवीभावसमासप्रकरणे सह सुपा इत्यारभ्य सूत्रत्रयस्य विचारः क्रियते। अस्य पाठस्य मुख्याः अंशाः भवन्ति यथा प्रस्तावना, उपोद्घातः, सह सुपा इति सूत्रार्थविचारः, सुपो धातुप्रातिपदिकयोः इति सूत्रार्थविचारः, इवेन समासो विभक्तिलोपश्च इति वार्तिकार्थविचारः, अव्ययीभावः इति सूत्रार्थविचारः इति। अन्ते पाठस्य सारस्य निरूप्यते। अतीते पाठे समासादिवृत्तौ जहत्स्वार्थावृत्तिः न कदञ्चिदपि आश्रियते किन्तु अजहत्स्वार्थावृत्तिरेव इति नागेशोपाध्यायस्य सिद्धान्तः निरूपितः। अस्मिन् अवसरे दीक्षितकौण्डभट्टादीनां मतं निराकृतं। नाम तेषां मते समासादिवृत्तौ जहत्स्वार्थैव शक्तिः इति, किन्तु सप्रमाणं तेषां मतं निराकृतं। यत्र अवयवार्थविरुद्धसमुदायार्थः तत्रैव जहत्स्वार्थः यथा कृष्णसर्पः इत्यादिषु स्थलेषु इत्युक्तं। तदनन्तरं समर्थः पदविः इति सूत्रं परिभाषासूत्रमेव न त्वधिकारसूत्रम् इत्यंशः विस्तरेण निरूपितः। ततः परम् अलौकिके विग्रहवाक्ये एव एकार्थी भावः भवति न तु समाससंज्ञायाम् इत्यंशः भाष्यप्रामाण्येन निरूपितः। तदनन्तरं महाभाष्यप्रामाण्यानुसारेण महता विस्तरेण समर्थः पदवी इति सूत्रस्य प्रयोजनानि च तत्र प्रतिपादितानि। एतावता सः पाठः अतीतः। सम्प्रत्यस्मिन् पाठे सह सुपा इति सूत्रस्य लघुव्याख्यानं, तत्र शेखरकाराणाम् आशयः, सूत्रे योगविभागस्य प्रयोजनं, समास तद्विशेषाणां समावेशः, सुबिति पदे सुपा इति च पदे एकत्वस्य विवक्षा क्रियते। अतएव महिष्याः अजायाश्च क्षीरमित्यत्र न समासः इति कैयटोपाध्यायस्य आशयवर्णनं, नागेशोपाध्यायैः तन्मतनिराकरणं। ततः अत्र जातिः विवक्ष्यते इति नागेशसिद्धान्तः। अस्मिन् सिद्धान्ते तदस्यास्त्यस्मिन् इति मतु इति सूत्रस्थ भाष्यप्रामाण्यं कैयटस्य स्वग्रन्थस्य तत्र प्रदर्शयिष्यते। ततः अस्य सूत्रस्य लक्षणत्वम् अधिकारत्वं च इति निरूपणं। नाम सहसुपा इति यत् सूत्रम् अस्य सूत्रस्य लक्षणत्वमपि भवति अधिकारत्वं च भवति इति। ततः सुपो धातुप्रातिपदिकयोः सूत्रस्य लघुव्याख्यानं, शेखररीत्या तदर्थविचारः, सुप् शब्देन प्रत्याहारस्यैव ग्रहणं न तु सप्तमी बहुवचनस्य इति प्रतिपादितम्। अङ्गस्य सुपः इति कथनाभावे हेतुः अवयवद्वारकसामर्थ्येऽपि समासः इत्यत्र भूतपूर्वः इति प्रयोगस्य उदाहरणता। ततः परम् इवेन समासो विभक्तिलोपश्च इति वार्तिकार्थविचारः। ततः अव्ययीभावः इति सूत्रस्य लघुव्याख्यानं, शेखररीत्या तद्विचारः इत्येवमाद्याः अंशाः अस्मिन् पाठे विस्तरेण विचारयिष्यन्ते। आदौ सह सुपा इति सूत्रस्य लघुव्याख्यानं क्रियते। अष्टाध्याय्यां द्वितीयाध्यायस्य प्रथमे पादे चतुर्थं सूत्रमिदं सह सुपा इति। सह सुपा इति पदविभागः द्विपदं सूत्रमिदं। समर्थः पदविधिः इति परिभाषा अत्र उपतिष्ठते। सुबामन्त्रिते पराङ्गवत्स्वरे इत्यस्मात् सूत्रात् सुप् इति पदमनुवर्तते। प्राक् कडारात् समास इति सूत्रम् अधिक्रियते। सुप् इति प्रत्ययहेतोः तदन्तग्रहणं, तथा च सुबन्तं सुबन्तेन सह समस्यते इति स्थूलतः अर्थः भवति। एवं स्थिते अस्मिन् सूत्रे सह इति योगविभागः क्रियते। सुबन्तं समर्थेन सह समस्यते इति अस्य प्रथमस्य सूत्रस्य अर्थः। योगविभागः इष्टसिद्ध्यर्थः यत्र कुत्रापि योगविभागः क्रियते इत्युक्ते
इष्टसिद्ध्यर्थ एव तेन क्वचित् सुबन्तं तिङन्तेनापि समस्यते किन्तु सर्वत्र नास्ति छन्दस्येव यथा पर्यभोषत् अनुव्यचलत् इति तदनन्तरं योगविभागानन्तरम् एतावत्पर्यन्तं सः इति सूत्रार्थः वर्णितः अनन्तरं सुपा इति द्वितीयं सूत्रम् अत्रापि सुबिदपदम् अनुवर्तते सुबन्तं सुबन्तेन सह समस्यते इति सूत्रार्थः उदाहरणं कृष्णश्रितः कृष्ण अं श्रिता सु इत्यलौकिकविग्रहवाक्यम् अत्र द्वितीया श्रितातीत इत्यादिना सूत्रेण द्वितीया तत्पुरुषसमासः भवति तदनन्तरं कुर्तद्धितसमासाश्च इति सूत्रेण समुदायस्य प्रातिपदिकसंज्ञा सुपो धातुप्रासूत्रेण सुपः लुकि कृष्णश्रित इति जाते विशिष्टात् सुप्रते अर्थविसर्गे च कृष्णश्रितः एतावता सः सुपा इत्यत्र एकमपि सूत्रं विभक्तं सः इत्येकं सूत्रं सुपा इति द्वितीयं सूत्रं सः इति योगविभागेन क्वचित् तिङन्तेष्वपि समासो भवति इति प्रतिपाद्यते द्वितीयं सूत्रं सुबन्तं सुबन्तेन सह समस्यते इत्यर्थबोधकं भवति अत्र शेखरकाराः सुबामन्त्रित इत्यतः सुप् इति वर्तते सुबन्तसहितं सुबन्तं समाससंज्ञकमित्यर्थः समस्यते इत्युक्तिस्तु अवधानां भिन्नयोः शब्दयोरनेन संश्लेषः क्रियते इति प्रतिपत्तेः तदनुसारेण सम्पूर्वकस्यास्यतेश्च संश्लेषः अर्थः प्राक्कडारात् इत्यत्र प्राग्रहणम् आवर्तते तेन प्राक् समाससंज्ञाः भवन्ति तत्संज्ञाः सन्तः अव्ययीभावादिसंज्ञकाः इत्यर्थात् तयोः समावेशः इति भाष्ये स्पष्टम् अन्यथा आकडारत्वात् पर्यायः स्यात् इति दिक् अत्र सुप् इति एकत्वं विवक्ष्यते तेन महिष्याः अजायाश्च क्षीरम् इत्यत्र सुबन्धसमुदायस्य न क्षीरशब्देन समासः इति कैयटादयः एवं सहसुपा इत्येतत् सूत्रसम्बद्धतया शेखरे पङ्क्तयः सन्ति सम्प्रति एतासां पङ्क्तीनां विवरणं प्रदीयते सुबामन्त्रिते पराङ्गवत् स्वरे इत्यतः सुबिदिपदम् अनुवर्तते सुप् सः सुप एतावत् किं जातं सूत्रे पदद्वयं वर्तते सः सुप इति सुप् इति पदं सुबामन्त्रिते पराङ्गवत् स्वर इत्यतः अनुवृत्तं तथा च सुप् सः सुप इति त्रयम् अधिकृतं वेदितव्यम् इतः परं यानि सूत्राणि आयान्ति तत्र इदं पदत्रयम् अधिक्रियते प्राक्कडारात् समास इति सूत्रमपि अत्र अधिक्रियते तथा च सुपा इत्युक्ते प्रत्ययग्रहणे तदन्तग्रहणं सुबन्तेन सहितं सुपु सुबन्तं समासः नाम समाससंज्ञकम् इत्यर्थः समस्यते नाम समासः प्राक्कडारात् सूत्रम् आवर्तते इत्युक्तं तत्र तेन कः अर्थः लभ्यते आवर्तेः किं प्रयोजनम् इत्युक्ते पूर्वं समाससंज्ञा भवति ततः अव्ययीभावादि विशेषसंज्ञाः भवन्ति उभयोः नाम समाससंज्ञायाः अव्ययीभावादीनां संज्ञानां च समावेशः भवति इत्यर्थः अन्यथा यदि आवृत्तिः नास्ति चेत् नाम प्राक्शब्दस्य कदाचित् समासत कदाचित् अव्ययीभावादिः संज्ञा इत्येवं रीत्या पर्यायतापत्तिः अत्र भाष्यं प्राग्वचनं किमर्थं प्राग्वचनं क्रियते प्रश्नः प्राक्कडारात् समास इत्यत्र प्राग्वचनं किमर्थं समाधानं प्राग्वचनं क्रियते समाससंज्ञायाः अनुवृत्तिर्यथा स्यात् केवलम् अव्ययीभावादयः विशेषसंज्ञाः एव न किन्तु समाससंज्ञापि तत्र भवति इति अक्रियमाणे प्राग्वचने अनवकाशाः अव्ययीभावादयः संज्ञाः समाससंज्ञां बाधेरन् ताः मा बाधिष्यता ताः इत्युक्ते तत्र मा बाधिष्यत इति प्राग्वचनं क्रियते इत्येवं रीत्या महाभाष्यं वर्तते सुस्पष्टम् अनेकिं ज्ञायते इत्युक्ते समाससंज्ञायाः अव्ययीभावादिसंज्ञादिभिः सह
समावेश एव आदौ समाससंज्ञा भवति ततः वीभावादेः विशेषसंज्ञा भवति कथनार्थमत्र प्राग्वचनं क्रियते अत्र कैयटादयः सह सुपा सुबन्तं सुबन्तेन सह समस्यते सुबित्यत्र प्रथमा विभक्ति अन्ते सुपा इत्यत्र च तृतीया विभक्ति अन्ते श्रूयमाणम् एकत्वं विवक्ष्यते सुप् इति पदम् अनुवृत्तं तच्च प्रथमा विभक्ति एकवचनान्तं सुपा इति पदमत्र श्रूयते तच्च तृतीया विभक्ति एकवचनान्तम् अत्र एकत्वं विवक्ष्यते सु इति प्रत्ययेन एवं टा इति प्रत्ययेन यदेकत्वम् उच्यते तत् एकत्वस्य अत्र विवक्षा क्रियते तेन एवं रीत्या एकत्वस्य विवक्षया किं साध्यते इत्युक्ते सुबन्तद्वयेन एकस्य सुबन्तस्य न समासः नाम सुप् सुबन्तं सुपा इत्युक्ते एकेनैव सुबन्तेन इति अर्थः भवति न तु सुबन्तद्वयेन अत एव जागृतश्रूयतां महिष्याः अजायाश्च क्षीरम् अत्र किं जातं सुबन्तद्वयं वर्तते महिष्याः षष्ठ्यन्तम् अजायाः षष्ठ्यन्तम् एताभ्यां द्वाभ्यां षष्ठ्यन्ताभ्यां क्षीरपदस्य तत्र समासः नैव भवति अन्यथा यदि अत्र एकत्वस्य विवक्षा नास्ति चेत् महिष्याः सुबन्तम् अजायाः इति सुबन्तं तथा च सुबन्तद्वयेन क्षीरशब्दस्य समासापत्तिः अतः अत्र एकत्वस्य विवक्षा क्रियते इति कैयटोपाध्यायस्य आशयः परेतु नाम कैयटोपाध्यायस्य मतम् इदानीं शेखरकारैः निराक्रियते अनुवाद्यत्वात् एकत्व अविवक्षैव किञ्च नाम एकत्वस्य विवक्षा नास्ति किञ्च तद्विवक्षायां यदि एकत्वस्य विवक्षा क्रियते चेत् एकेनैव केनचित् सुबन्तेन किञ्चित् एकं सुबन्तं समस्येत न तु अन्यैः अन्यानि तस्मात् सुबित्यादौ नाम सुबित्यादौ इत्युक्ते सुप् इति पदे सुपा इति च पदे जाति विवक्षा एवञ्च यथा स्वाङ्गग्रहणेन स्वाङ्गसमुदायस्य न ग्रहणं स्वाङ्गत्वस्य प्रत्येकं समाप्तत्वात् एवं सुबन्तत्वादेरपि प्रत्येकं समाप्तत्वेन सुबन्तादिग्रहणेन न सुबन्तादिसमुदायस्य ग्रहणम् इति न उक्तदोषः स्पष्टं चेदं मतुप् सूत्र समर्थसूत्रयोर्भाष्ये अत्र यद्यपि विवरणम् अग्रे दीयते किन्तु झटिति किञ्चित् आलोचनमागतम् इदानीं तर्हि महिष्याः अजायाश्च क्षीरमित्यत्र कथमित्युक्ते भोः सुबन्तस् अस्माभिः किमुक्तं सुबन्तं सुबन्तेन सह समस्यते इत्युक्ते तत्र यथा स्वाङ्गसमुदायः स्वाङ्गं न भवति विशिष्य पृथक् पृथक् एकस्यैव स्वाङ्गत्वं यथा पाणिपादं पाणी च पादौ च पाणिः स्वाङ्गं भवति पादः स्वाङ्गं भवति पाणिपादम् इति समुदायः स्वाङ्गं यथा न भवति एवं सुबन्तत्वं नास्ति इत्येवं रीत्या दोषः वार्यते स्पष्टं चेदं मतुप् सूत्र समर्थसूत्रयोर्भाष्ये नाम तदस्यास्मिन्नपतिसूत्रे भाष्ये समर्थसूत्रभाष्ये च स्पष्टमिदं तत्रत्य कैयटादीनां तु प्रमाद एव यद्यपि कैयटेन तत्र उक्तम् एकत्वं विवक्षते इति प्रमादे अत एव विभक्तिश्च इति सूत्रे प्रतिप्रत्ययं विभक्तिसंज्ञा इति पक्षे प्रथमयोरित्यादौ विभक्तिसमुदायस्य विभक्तिग्रहणेन अग्रहणात् प्रथमयोः प्रत्यययोरेव ग्रहणं प्राप्नोति इत्युक्तं कैयटेन इत्यन्यत्र विस्तरः इति मूलपङ्क्तयः विवरणं प्रदीयते अनुवाद्यत्वात् इति नाम उद्देश्यत्वात् इत्यर्थः एकत्वस्य न विवक्षा ग्रहं सम्मार्ष्टि इति वर्तते तत्र ग्रहः इत्युक्ते पात्रविशेषः तत्र यद्यपि बहवः ग्रहाः सन्ति किन्तु ग्रहम् इत्येकवचनम् उक्तम् उद्देश्यग्रहगतस्य एकत्वादेः यथा न विवक्षा नाम यावन्तग्रहाः सन्ति एकैकमपि ग्रहम् अयं सम्मार्ष्टि इत्यर्थः अतः एकत्वस्य तत्र विवक्षा नास्ति तद्वत् प्रकृतेऽपि किञ्च पाणिपादम् इति
सुबन्धसमुदायः यथा स्वाङ्गं न भवति तद्वत् अत्र सुबन्धसमुदायस्य सुबन्धत्वं नास्ति। एवञ्च स्वाङ्गत्वं यथा प्रत्येकमेव समाप्तं सुबन्धमपि प्रत्येकमेव समाप्यते। तदस्यास्त्यस्मिन् मतुपितसूत्रस्थं भाष्यमत्र मानम् इत्युक्तं शेखरकारैः। सम्प्रति तद्भाष्यग्रन्थं किञ्चित् परिशीलयामः। अथेह कस्मान्न भवति चित्रा गावो यस्य सन्तीति, नाम धनम् अस्यास्तीति धनवान्, कीर्तिः अस्यास्तीति कीर्तिमान्, गुणः अस्यास्तीति गुणवान् इत्यथा तदस्यास्तिन् मधुप्रत्ययः विहितः। एवं चित्राः गावः यस्य सन्ति इत्यस्मिन् अर्थे मधुप्रत्ययः कुतः न भवति इति शङ्का कृता। अथेह कस्मान्न भवति चित्राः गावः यस्य सन्ति इति प्रश्नः। तदुपरि आक्षेपः, कुतः कस्मान्न भवति, किम् अवयवात् वा आहो स्वित् समुदायात् इति तदुपरि आक्षेपः। समाधानोच्यते अवयवात् कस्मान्न भवति इति चेत् असामर्थ्यात्। कथमसामर्थ्यं, सापेक्षमसमर्थवत् इति। अनया रीत्या अवयवात् कस्मान्न भवति, असामर्थ्यात् कथमसामर्थ्यम् इत्युक्ते सापेक्षमसमर्थं भवति इति तत्र भाष्यकारण पङ्क्तयः सन्ति। तदनन्तरम् एतावत् न समाप्तं। समुदायात् तर्हि कस्मान्न भवति, अवयवात् कुतः नास्ति इत्युक्ते सामर्थ्याभावात्। भवतु तत्र समुदायात् नाम चित्राः गावः इति सन्ति यस्मिन् नाम चित्रु इति समुदायात् कस्मान्न भवति इत्युक्ते अप्रातिपदिकत्वात्। ननु च भो आकृतौ शास्त्राणि प्रवर्तन्ते तद्यथा सुप्सुपा इति वर्तमाने अन्यस्य च समासो भवति चेत् सत्यमेवमेतत्। एतावत्पर्यन्तं मधुविषयं प्रस्तुत्य सम्प्रति सुप्सुपा इति वर्तमाने अन्यस्य समासो भवति। सत्यमेवमेतत् आकृतिस्तु प्रत्येकं परिसमाप्यते। इदानीम् इयं पङ्क्तिः अस्माकमत्र आवश्यका। यावत्ये तत्परिसमाप्यते ज्ञाप्रातिपदिकादि तावतः उत्पत्त्या भवितव्यम्। अवयवे चैतत् परिसमाप्यते न समुदाये, अतः सुबन्तसमुदायः सुबन्तं न भवति इत्यत्र इदं भाष्यं प्रमाणम्। अत्र केरटोपाध्यायः संख्यायाः विवक्षितत्वात् एकस्यैव सुबन्धस्य एकेनैव सुबन्धेन समासः बहूनां न भवति इत्यर्थः इति स्वानुकूलतया कैयटस्सः तत्र व्याख्यानं कृतवान्। पशुना यजेत इत्यत्र अनेकस्य पशोः उपादानाभावः यथा तद्वद् अत्रापि इत्येवं रीत्या अत्र एकत्वस्य विवक्षा क्रियते इति स्वानुकूलतया भाष्यार्थं प्रदर्शितवान् कैयटोपाध्यायः। तत् अग्रे निराकरिष्यते। परे तु सुप्सुपा इति वर्तते इति भाष्यस्य आकृतिस्तु प्रत्येकं समाप्यते इत्याशयः। एवञ्च एकत्वविवक्षा कर्तुम् अशक्या इति भावः। यथा स्वाङ्गत्वजनपदत्वादेः प्रत्येकं समाप्य तयोस्तत्वेन न ग्रहणं तथा प्रकृतेऽपि। नाम स्वाङ्गसमुदायः स्वाङ्गं न भवति, जनपदसमुदायः जनपदत्वेन न गृह्यते, तद्वत् प्रकृतेऽपि। एकः यः स्वाङ्गवाचकशब्दः इत्येतावत एव ततः लाभात्। एवञ्च उद्देशगता संख्या अविवक्षितैव इति मीमांसकसिद्धान्तविरोधोऽपि नास्ति ग्रहं सम्मार्ष्टि इत्याहुः। अतः कैयटाशयः प्रमाद एव। कैयटेन प्रमादादिदमुक्तं किमिति अत्र एकत्वस्य विवक्षा क्रियते इति। प्रसङ्गात् विभक्तिश्च इति सूत्रस्थभाष्यग्रन्थोऽप्यत्र प्रस्तूयते। त्रीणि त्रीणीत्यनुवर्तते उताहो न किञ्चातः। नाम अत्र प्रश्नः कः इत्युक्ते विभक्तिश्च इति सूत्रं। ततः पूर्वसूत्रं भवति अष्टाध्यायीपाठक्रमे तिङस्त्रीणि त्रीणि प्रथममध्यमोत्तमाः इति। तस्मात् सूत्रात् नाम तिङस्त्रीणि त्रीणि इत्यस्मात् सूत्रात् विभक्तिश्च इति सूत्रे त्रीणि त्रीणि इति पदम् अनुवर्तते वा न वा इति प्रश्नः कृतः। त्रीणि त्रीणि इत्यनुवर्तते उताहो न इति। किञ्चातः इति चेत् यद्यनुवर्तते अष्टन आविभक्ति इत्यात्मन्न प्राप्नोति। तस्य आशयः कः इत्युक्ते त्रीणि त्रीणीति यदि अनुवृत्तिः तर्हि
अष्टन आविभक्तौ इत्यत्र विभक्तौ परतः इत्युक्ते यत्र एकवचनं द्विवचनं बहुवचनं एतत् त्रितयमपि यत्र परं भवति तत्रैव इत्युक्ते अष्टन शब्दः नित्यं बहुवचनान्तः बहुवचनमे तत्र भवति त्रीणि त्रीणि इत्युक्ते एकवचनं द्विवचनं न भवति इति हेतोः तत्र आत्मन् न प्राप्नुयात् भवतु अनुवृत्तिः नास्ति यद्यनुवर्तते च तयं दोषः अथ निवृत्तं तदानीं दोषः अस्ति प्रथमयोः पूर्वस्वर्णः इत्यत्र प्रत्ययोरेव ग्रहणं प्राप्नोति प्रथमयोः पूर्वस्वर्णः इति वर्तते प्रथमयोः इत्युक्ते प्रत्ययोरेव ग्रहणं प्राप्नोति नाम सु औ तयोर्ग्रहणं प्राप्नोति अस्माकं प्रथमयोः इत्यनेन किं विवक्षितम् इत्युक्ते सु औ जस् अम् औट् शस् नाम प्रथमाशब्देन षण्णामत्र ग्रहणम् अभीष्टं किन्तु द्वयोरेव प्रत्ययोः ग्रहणं प्राप्नोति इति भाष्यम् अत्र कैयटः प्रत्येकं संज्ञित्वे विभक्ति समुदायस्य विभक्तिग्रहणेन अग्रहणात् प्रथमयोः इति समुदायद्वयापेक्षा अनुत्पत्तौ प्रत्ययोरेव द्वयोर्ग्रहणं प्राप्नोति इत्यर्थः जाग्रते पश्यन्तु प्रत्येकं संज्ञित्वे विभक्ति समुदायस्य विभक्तिग्रहणेन अग्रहणात् प्रथमयोरिति समुदायद्वय अनुत्पत्तौ प्रत्ययोरेव ग्रहणं प्राप्नोति इति कदा अयं दोषः प्रत्येकं संज्ञितेन प्रत्येकं संज्ञा इति तत्र विवक्षितम् अत एव शङ्का इति अयमेव कैयटग्रन्थः उचितः न तु तत्र समर्थसूत्रे वा मतसूत्रे वा भाष्ये कैयटग्रन्थः यः वर्तते स तु प्रमादात् इति नागेशोपाध्यायस्य सिद्धान्तः अनन्तरं तत्र सः इति योगः विभज्यते तेन छन्दस्यपि क्वचित् यथा अनुव्यचलत् इत्युक्तं पर्यभूषतु अनुव्यचलत् अनोः व्यचलत् इत्यनेन शेखरकारण पंक्तयः अनुव्यचलत् अनु वि इत्युपसर्गद्वयपूर्वकात् चलगतौ धातुः अनु अनोः व्यचलत् इत्यनेन वेश्च अचलत् इत्यनेन युगपत् समासः अनु इति सुबन्तेन व्यचलत् इति समुदायेषु समर्थत्वात् सुपा इति नाम द्वितीयं सूत्रं योगविभागात् परं द्वितीयं सूत्रं भवति सुपा इति इदं लक्षणम् अधिकारश्च नाम सुबन्तं सुबन्तेन सह समस्यते इत्यधिकारम् एवं लक्षणमपि इत्यर्थः समासस्य किं लक्षणम् इत्युक्ते सुबन्तं सुबन्तेन यत्र समस्यते तत्र समासः इति अन्त्ये फलं तु नाम अयम् अधिकारः इति चेत् किं फलम् इत्युक्ते देवः करोति मातुः स्मरति इत्यादौ विशेषण समास षष्ठी समासयोरभावः अत्र नागेशाश्रयः अनु वि इत्युपसर्गद्वयपूर्वकात् चलधातोः लङ् प्रथमपुरुषैकवचनान्तं रूपम् अनुव्यचलत् सुबित्येकत्वविवक्षणात् वि इत्यस्य पूर्वं समासः पश्चात् अनोः नित्यसमासत्वात् लोपस्याकल्यस्य इति यलोपनः तत्र प्रश्नः कः इत्युक्ते अनुव्यचलत् इत्यत्र वि अचलत् यणादेशः कृतः व्यचलत् अत्र लोपस्याकल्यस्य इति सूत्रेण यकारस्य लोपः कुतो न भवति इति चेत् नित्यासमासे वाक्ये तु सा विवक्षामपेक्षते नित्यसमासत्वात् लोपस्याकल्यस्य इति सूत्रेण तत्र यकारस्य लोपो न तिङतिङः अधिङन्तं पदं तिङन्तेन सह समस्यते क्षन्तव्यं तिङ् अतिङः तिङन्तं पदम् अतिङन्तेन समस्यते इति सूत्रेण तत्र निघातस्वरः अनुदात्तस्वरः गतिर्गतौ इति सूत्रेण अनु इत्यस्य निघातस्वरः इकारस्य णआदेशः ततः उदात्तस्वरितयोर्यणस्वरितोऽनुदात्तस्य इति सूत्रेण व्यचलत् इत्यत्र अट् यः अकारः स्वरिते तस्य स्वरितस्वरः अनन्तरं सहसुपा इति लक्षणम् अधिकारस्य इत्युक्तं नागेशोपाध्याये अधिकारत्वादेव देवः करोति मातुः स्मरति इत्यादौ कर्मधारयः नास्ति अन्यथा किं स्यात् नीलञ्च तत् उत्पलञ्च नीलोत्पलम् इत्यत्र यथा कर्मधारयसमासः देवः करोति उभयं
प्रथमान्तम् इति तस्य आशयः कर्मधारे समासः स्यात् अतः अस्माभिः किमुक्तं सुबन्तं सुबन्तेन सह समस्यते इत्युक्ते देवासु सुबन्तं करोति सुबन्तं नास्ति तिङन्ति हेतोः तत्र न एवमेव नापि षष्ठी समासः षष्ठी तत्पुरुषोऽपि तत्र न भवति इति एतावता सहसुपा इति सूत्रस्य व्याख्यानं सम्पन्नम् अनन्तरम् अस्मिन् पाठे द्वितीयं सूत्रं सुपो धातुप्रातिपदिकयोः इति तस्य लघुव्याख्यानम् अष्टाध्याय्यां द्वितीयाध्यायस्य चतुर्थे पादे एकसप्ततितमं सूत्रमिदं सुपो धातुप्रातिपदिकयोः इति सुपः धातुप्रातिपदिकयोः इति पदविभागः द्विपदं सूत्रमिदं धातुश्च प्रातिपदिकञ्च धातुप्रातिपदिके तयोः धातुप्रातिपदिकयोः इति इतरेतरयोगद्वन्द्वः अनन्तरं धातुश्च प्रातिपदिकञ्च धातुप्रातिपदिके तयोः इत्यत्र षष्ठी विभक्तिः वर्तते इयं षष्ठी अवयवावयविभावे षष्ठी षष्ठ्याः सम्बन्धो अर्थः चजसम्बन्धः प्रकृते कः इत्युक्ते अवयवाविभावरूपसम्बन्धः अनन्तरं निक्षत्रियार्षितो लुगणयोः इत्यस्मात् सूत्रात् लुक् इति पदम् अनुवर्तते तथा च धातोः प्रातिपदिकस्य च अवयवस्य सुपः लुक् इत्येवं रीत्या सूत्रार्थः लभ्यते आद्यस्य नाम धात्ववयवस्य सुपः लुक् इत्यत्र उदाहरणं भवति पुत्रीयति जाग्रते श्रूयतां पुत्रम् आत्मनः इच्छति इति विग्रहवाक्यं नाम पुत्रम् इत्युक्ते अलौकिकविग्रहवाक्यं कथं भवति पुत्र अम् अनन्तरम् इच्छायामर्थे तत्र क्यच् सुपात्मनः क्यच् क्यच् नाम पुत्र अम्मु य इति स्थिते सनाद्यन्ता धातवः इति सूत्रेण समुदायस्य तस्य धातोः नाम क्यजन्तस्य धातोः अवयवः अयम् अम् सुप् अवयवः भवति इति हेतोः तस्य लुक् क्रियते पुत्राय क्यजचे सूत्रेण इत्वं क्रियते पुत्रीय अनन्तरं लट् तिप् इत्यादिकं भवति पुत्रीयति इति नाम धातोरवयवस्य सुपः लुक् इत्यत्र उदाहरणं पुत्रीयते यत्र क्यजन्तस्य धातुसंज्ञाम् आदाय तस्य धातुत्वेन तस्य धात्ववयवत्वात् अमः लुक् इति एवं प्रातिपदिकावयवस्य प्रसिद्धमेव यथा राजपुरुषः राजन्नस् पुरुषासु इत्यवस्थायां षष्ठी इति सूत्रेण यदा षष्ठी तत्पुरुषसमासः कृतः तदानीं कुर्तद्धितसमासास्य सूत्रेण समुदायस्य प्रातिसंज्ञा वर्तते तेन प्रातिपदिकावयवत्वेन नसु सु इत्यनयोः सुप् इत्यनयोः तत्र लुक् भवति इत्येवं रीत्या धात्ववयवस्य सुपः लुक् इत्यत्र उदाहरणं भवति पुत्रीयति इति प्रातिपदिकावयवस्य सुपः लुक् इत्यत्र उदाहरणं भवति राजपुरुषः इति एवं स्थिते अस्मिन् सूत्रे सुपः इति पदं श्रूयते अत्र सुप् इत्युक्ते प्रत्याहारो वा नाम प्रथमा विभक्ति एकवचने सु इत्यारभ्य सप्तमी बहुवचने पकार सुपु तत्र प्रत्याहारस्य ग्रहणं वा नो चेत् सप्तमी बहुवचनस्य ङि ओसु सुपु तस्य ग्रहणं वा इति चेत् प्रत्याहारस्यैव अत्र ग्रहणं न सप्तमी बहुवचनस्य कथमिदं वक्तुं शक्यते इति चेत् अग्रे पञ्चम्या स्तोकादिभ्यः इत्येकं सूत्रं स्तोकान् मुक्तः इत्यत्र अलुग् विधीयते जाग्रते श्रूयतां नाम कस्य स्तोकान् मुक्तः इत्यत्र स्तोकाङसि मुक्तासु इति स्थिते पञ्चमी तत्पुरुषे सति वस्तुतः लुक् प्राप्तः सः लुक् अत्र वार्यते अलुक् क्रियते इति नाम यदि सुप् इति शब्देन सप्तमी बहुवचनस्य ग्रहणं स्यात् अत्र सप्तमी नास्ति सप्तमी यदा नास्ति लुकः प्रसङ्गेव नास्ति यदि लुक् प्राप्नोति चेत् तद्वारणार्थं पञ्चम्या स्तोकादिभिः सूत्रेण अलुक् विधानं कर्तव्यं तच्च व्यर्थं सत् किं ज्ञापयति इत्युक्ते अस्मिन् सूत्रे सुप् इति शब्देन प्रत्याहारस्य ग्रहणम् इति प्रत्याहारस्य ग्रहणम् इत्युक्ते ङसि इत्यपि सुप् भवति इति हेतोः अत्र लुक् प्राप्तः तद्वारण स्तोकान् मुक्तः इत्यत्र तद्वारणार्थं पञ्चम्या स्तोकादिभिः सूत्रं चरितार्थं भवति अनया रीत्या अस्मिन् सूत्रे सुपः इति प्रत्याहारः एव गृह्यते न तु सप्तमी बहुवचनम् इति सिद्धम् अनन्तरं शेखरकाराः एतत् सूत्रार्थविचारं कथं कुर्वन्ति सुपोधा नाम सुपोधातु प्रातिपदिकयोः अङ्गनिमित्तस्य सुपः इत्यर्थभ्रमवारणाय अङ्गस्य सुपः इति नोक्तम्
तत्र प्रश्नक इत्युक्ते धातुः अङ्गं भवति, प्रातिपदिकम् अङ्गं भवति, यस्मात् प्रत्ययविधिस्तदादि प्रत्ययङ्गं। धातोः प्रत्ययाः विधीयन्ते, प्रातिपदिकात् प्रत्ययाः विधीयन्ते। अतः धातुप्रातिपदिकयोः इति दीर्घनिर्देशापेक्षया अङ्गशब्दं स्वीकृत्य सुपो धातुप्रातिपदिको इति मास्तु, सुपोऽङ्गस्य नाम अङ्गावयस्य सुपः लुक् इत्युक्ते उभयोर्ग्रहणं भवति किल इति चेत् तदानीं दोषः अङ्गनिमित्तस्य सुपः इत्यर्थ भ्रमवारणाय अङ्गस्य सुपः इति नोक्तम् इति विवरणं दीयते। धातोः प्रातिपदिकाच्च प्रत्ययाः विधीयन्ते उभयोरप्यङ्गसंज्ञा। तत्र लाघवात् सुपोऽङ्गस्य इत्येव सिद्धे गुरुन्यासः किमर्थः? समाधानम् अङ्गसंज्ञाजनकस्य सुपः लुक् इत्यर्थः स्यात्। तथा च रामः इति वर्तते। जागृते श्रूयतां, राम इति प्रातिपदिकं प्रथमविभक्ते एकवचने सोजसमित्यान् सुप्रत्ययः कृतः। इदानीं भौदुक्तरीत्या सुपोऽङ्गस्य इत्युच्यते चेत् अत्र सुप्रत्ययस्य प्रवृत्तो निमित्तं भवति अङ्गं राम इति। अतः तादृश अङ्गस्य सुपः लुक् इत्युक्ते रामः इत्यत्र श्रूयमाणस्य सु इत्यस्यापि न केवलं रामः इति सर्वत्रापि रामो रामः सर्वत्र अङ्गसंज्ञाजनकस्य स्वादेः लुगापत्तिः। तद्दोषवारणाय धातु नाम अङ्गस्य इत्यनुक्त्वा धातुप्रातिपदिको दीर्घः न्यासः कृतः। अनन्तरं भूतपूर्वः इत्यत्र भूतपूर्वे चरडिति निर्देशेन पूर्वनिपातः इति। पूर्वनिपात इति भूतशब्दस्यैव इत्यर्थः। अन्यथा विनिगमनाविरहेण प्रथमानिर्दिष्टत्व विशेषात् अनियमः स्यादिति भावः। अत एव निर्देशात् ईदृशे विषये अवयवद्वारकसामर्थ्यैव अस्य प्रवृत्तिः। विस्पष्टपटरीत्यादावपि विस्पष्टादीनुगुणवचनेषु इति गमकं बोध्यं। तत्र हि विस्पष्टम् इत्यादि पटुत्वादिविशेषणम् इति कैयटे स्पष्टम्। शेखरकारणमयमाशयः पूर्वं भूतः इत्यर्थे सह सुपा इति सूत्रेण समासः क्रियते, सुब्लिक् क्रियते, पूर्वभूतः इति भवितव्यं किल। किन्तु भूतपूर्वे चरटि निर्देशेन भूतशब्दस्य पूर्वनिपातः इति कौमुदी। अत्र शेखरकाराः वदन्ति भूतशब्दस्यैव पूर्वनिपातः इत्यर्थः। भूतशब्दस्य पूर्वनिपातः इत्युक्ते भूतशब्दस्य भूते कदाचित् पूर्वशब्दस्यापि निपातः स्यात्, तथा न भूतशब्दस्यैव पूर्वनिपातः इत्यर्थः। अन्यथा विनिगमनाविरहात् उभयोरपि प्रथमानिर्दिष्टत्वेन नाम पूर्वासु भूतासु प्रथमानिर्दिष्टत्वेन अत्र प्रथमानिर्दिष्टं समासविसर्जनम् इति सूत्रेण उभयोरपि विसर्जनं ज्ञात्वात् कदाचित् पूर्वशब्दस्यापि पूर्वनिपातः स्यात्। अतः अनेन भूतस्यैव पूर्वनिपातः। एतन्निर्देशादेव अवयवद्वारकसामर्थ्येपि समासः। अत्र जागृते श्रूयतां भूतः इत्यत्र पूर्वं भूतः इत्यद्वर्तते पूर्वपदार्थस्य भूतशब्दार्थे नान्वयः, किन्तु भूतशब्दार्थ एकदेशे भूधात्वर्थे अन्वयः। तदेव प्रकृते क्तार्थैव प्रधानं तेन च पूर्वमिति न समर्थं भवनक्रियया एव तस्य अन्वयात्। एतावत् किं भवति इत्युक्ते अवयवद्वारकसामर्थ्यम् अत्र वर्तते इति। एवं विस्पष्टपटुः इति उदाहरणं। विस्पष्टशब्दार्थस्य पटुशब्दार्थे नान्वयः, किन्तु पटुशब्दार्थ एकदेशे पटुत्वे अन्वयः। विस्पष्टम् इति क्रियाविशेषणं तीर्णपुंसकत्वम्। अनेन किं ज्ञायते इत्युक्ते सामर्थ्यं नाम अवयवद्वारको सामर्थ्यम् अत्र स्वीक्रियते इति स्पष्टं लभ्यते। अनन्तरम् इवेन समासो विभक्त्यलोपश्च इति वार्तिकम्। यथा जीमूतस्येव इव शब्देन समासः, यदा समासः भवति वस्तुतः सुपोधात्परसूत्रेण लुक् कर्तव्यः, किन्तु इवेन समासः विभक्त्यलोपश्च विभक्तेः लुक् नास्ति। सह सुपा इत्येव समासः। अत्र समासस्तु जीमूतस्यैव इत्यत्र सह सुपा इति नाम जीमूताङ्गस् इव इति स्थितिः सह सुपा इति सूत्रेण समासः। इवेन समासो विभक्तिलोपस्य इति वार्तिकेन किमुच्यते इत्युक्ते केवलं लुक् अभावः विधीयते इति स्थूलतः। अत्र शेखरकाराः इवेनेति न इवेन समासो विभक्तिलोपस्य इति वार्तिकस्य व्याख्या।
हरीतकीं भुङ्क्ष्वराजन्मातेव हितकारिणीम् इति प्रयोगः वर्तते। मातेव हितकारिणीम् इत्यसाध्वेव तिङ्समानाधिकरणे प्रथमा अभिहिते प्रथमा इति वार्तिकस्वारस्येन प्रथमायाः तत्र तत्र कारकविभक्तित्वोक्तपरभाष्य प्रामाण्येन च क्रियायोगे एव प्रथमायाः प्रवृत्त्या माते इति प्रथमायाः मातृसदृशीम् इत्यर्थे असाधुत्वात् इत्यन्यत्र विस्तरः। एतद्योगविभागसिद्धसमासस्य विशेषसंज्ञा न सन्त्येव। नाम योगविभागेन यत्र समासः सिद्धः तत्र केवलसमासः इत्युच्यते, तत्र अवीभावादिसंज्ञा न भवति। तत्तदधिकारेषु अपाठात् जीमूतस्येवेति। अत्र भवतु इदानीम् अव्ययविभक्ति इत्यादिना सूत्रेण यथार्थे, नाम यथाशब्दस्य सादृश्यमित्यर्थः, युवशब्दस्यापि सादृश्यमित्यर्थः। अतः यथार्थे अवीभावसमासः कुतो न इत्युक्ते अत्र यथार्थत्वादिप्रयुक्त अवीभावसमासस्तु न, तत्र तस्येव इति वर्तते। अन्यथा किं स्यात्, युवशब्दस्य पूर्णिपातः स्यात् अवीभावसमासः इति स्वीक्रियते चेत्। अत्र हरीतकीं भुङ्क्ष्वराजन् मातेव हितकारिणीम् इति क्वचित् प्रयोगः वर्तते। अत्र नागेशोपाध्यायः वदन्ति मातेव इत्यत्र प्रकृतवार्तिकेन विभक्तिलोपः इति केचन वदन्ति न। कुतः? अयं प्रयोग एव न साधुः। कुतः? मातृप्रतियोगिकसादृश्यवती मातेव इत्युक्ते मातृसादृश्यं कस्यामिति मातरि, अतः मातृप्रतियोगिकसादृश्यवती इत्यर्थः। मातुः सादृश्ये प्रतियोगित्वेन अन्वयः न क्रियायाम् अन्वयः नास्ति इति। अतः प्रथमायाः कारकत्व अनापत्तिः, प्रथमभक्तेः कारकत्वं बहुत्र अङ्गीकृतं, किन्तु इदानीं कारकत्वं न स्यात्। सुपा इति योगविभागेन एतद्वार्तिकार्थः सिद्धः। इत्थं सिद्धस्य तत्पुरुषादि विशेषसंज्ञाः न भवन्ति। अतः योगविभागेन यत्र समासः स्वीकृतः वर्तते तत्र तत्पुरुषः अवीभावः द्वन्द्वः बहुरीति विशेषसंज्ञाः न भवन्ति, केवलसमासः इति। तदनन्तरं प्रश्नः, योग्यता वीप्सा पदार्थ अनतिसादृश्यानि यथार्थाः इत्युक्तं, तर्हि सादृश्ये अर्थे जीमूतस्येव इति प्रयोगः अस्ति वा न वा इत्युक्ते न भवति। कुतः इत्युक्ते तत्र तस्येव इति निर्देशात्। एतावता इवेन समासो विभक्तिलोपश्च इति वार्तिकस्य व्याख्यानं सम्पन्नम्। अनन्तरम् अव्ययीभावः इति सूत्रार्थविचारः। अष्टाध्याय्यां द्वितीयाध्यायस्य प्रथमे पादे पञ्चमं सूत्रमिदम् अव्ययीभावः इति एकपदात्मकमिदम् अधिकारसूत्रम्। अव्ययविभक्ति इत्यादिभिः विहितानां समासानाम् अवीभावसंज्ञा अनेन विधिना इतः परं वक्ष्यमाणानाम् अवीभावः इत्यादि अवीभावसंज्ञा भवति इति संज्ञाधिकारोऽयम्। अत्र अव्ययीभावः यथा अघटः घटो भवति, घटी भवति, अस्पष्टं स्पष्टं भवति, स्पष्टी भवति, तद्वत् अनव्ययम् अव्ययं भवति इत्यस्मिन् अर्थे भवतेर्णस्योपसङ्ख्यानम् इति वचनेन कर्तरि न प्रत्ययः। महासंज्ञाकरणं नाम अव्ययीभाव इत्यत्र अनव्ययम् अव्ययं भवति। अव्यय इत्युपदपूर्वकात् भूधातोः भवतेर्णस्योपसङ्ख्यानम् इति वचनेन कर्तरि न प्रत्ययः भवति। तेन वृद्धिः भवति। भौ आवादेशे भावः अस्य चो अवर्णस्य ईर्ष्याचो। महासंज्ञाकरणम् अव्ययीभावः इति महासंज्ञाकरणं प्राचामनुरोधात्। अनव्ययम् अव्ययं भवति इत्यर्थे पूर्वोक्तरीत्य अव्यय इत्युपदपूर्वकात् भूधातुः भवतेश्च इति णः। ऊकारस्य ऊर्ध्वौ अवकारे आवादेशे च च्वि प्रत्ययः अस्य च्वि इति ईत्वम्। महासंज्ञाकरणं प्राचामनुरोधः। अत्र किं मानमित्युक्ते भाष्यमेव। किमर्थं महती संज्ञा क्रियते इति भाष्ये शङ्का कृता। समाधानम् अन्वर्थसंज्ञा यथा विज्ञायेत अनव्ययम् अव्ययं भवति इत्यव्ययीभावः। अव्ययीभावः अव्ययसंज्ञो भवति इत्येतन्न वक्तव्यं भवति इति अन्वर्थसंज्ञायाः प्रयोजनं तत्र दर्शितम्। अनया रीत्या अस्मिन् पाठे सह सुपा इति सूत्रस्य आदौ लघुव्याख्यानं, शेखररीत्या तद्विचारः, सुप् इत्यत्र एकत्वस्य विवक्षा क्रियते इति कैयटादीनां मतं, तन्निराकरणं,
ततः सुपो धातुप्रातिपदिक सूत्रार्थ विचारः सुबिति प्रत्याहार ग्रहणमिति तत्र निरूपणम् अवयवद्वारक सामर्थ्येपि समासः इत्यत्र भूतपूर्व इति प्रयोगः उदाहरणत्वेन दर्शितः ततः इवेन समासो विभक्तिलोपस्य इति वार्तिकार्थ विचारः अन्ते अवीभाव इति सूत्रार्थ विचारश्च जातः इत्येतावता अयं पाठः समाप्तः इति शम्।